नमस्कारः श्रोतारः, भवतां हार्दिकम् अभिनन्दनमस्ति इह संस्कृत साप्ताहिकी कार्यक्रमे। अहमस्मि लता, कार्यक्रमस्य प्रवाचिका। आयान्तु ऋग्वेदे उक्तेन मन्त्रेण समं कार्यक्रमं समारभामहे। ओम अतितृष्टं ववक्षिथाथैव सुमना असि प्राप्राण्ये यन्ति पर्यन्य आसते येषां सख्ये असि श्रितः। अर्थात् विद्यार्थं पिपासुभ्यः जलरूपिणीं विद्याज्ञानं प्रदाय ये जनाः तृप्तं कुर्वन्ति, मोदं च प्रापयन्ति, ते एव जगति पूजनीयाः भवन्ति अथ सम्मानं प्राप्नुवन्ति। एतादृक् एव मूल्यज्ञान समन्वितम् अस्ति अस्मदीयं संस्कृतं वाङ्मयम्, यस्य प्रतीकमात्रं भवन्तः एतस्मिन् कार्यक्रमे क्रमेण अनुभविष्यन्ति। किमधिकं तावत् सर्वादौ सुभाषितं प्रस्तौमः। सुभाषितं गायति डॉक्टर रूपलाल शर्मा। गते शोको न कर्तव्यो भविष्यं नैव चिन्तयेत् वर्तमानेन कालेन वर्तयन्ते विचक्षणः। अर्थात बीते हुए समय का शोक नहीं करना चाहिए और भविष्य के लिए परेशान नहीं होना चाहिए। बुद्धिमान तो वर्तमान में ही कार्य करते हैं। श्रोतृवृन्दाः, प्रसंगपरकीया अस्ति कार्यक्रमस्य अग्रिमा श्रृंखला। शृण्वन्तु तावत् नरेन्द्र दत्त सेमवाल स्वरान्वितं सुमधुरं प्रसंगप्रभागम्। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोन् भूतं यथा निद्रया साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नम इदम् श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये। सञ्चरणशीलाः श्रीमन्तः श्रोतृजनाः, इदानीम् आसप्ताहं प्रवर्तमानाः घटनाः एतस्मिन् साप्ताहिक वार्ताभागे प्रस्तोष्यन्ते। तावत् जगतः घटनाक्रमाः संकलय्य भवतां समक्षं प्रस्तौति डॉक्टर सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्रमोदिनोक्तं यत् प्रवर्तमानेक आय व्यय पत्रकेऽस्मिन् वैश्विक हरितोर्जा विपण्यां देशस्य भूमिका प्रामुख्यरूपेण सुनिश्चेष्यति। विदेशमन्त्रिणा डॉक्टर सुब्रह्मण्यम जयशंकरेण उदीरितं यत् G20 सम्मेलनं डिजिटल जगति विवरण सुरक्षा, विवरण गोपनीयतायाः च समाह्वानेषु विचारयिष्यति। नागालैंड मेघालय राज्ययोः विधानसभा निर्वाचनाभियानानि चरमस्तरे प्रचलन्ति। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया नवदिल्ल्यां संगीत नाटक अकादम्याः पुरस्काराः प्रदत्ताः। रक्षा सचिवेन गिरिधर अरमाने श्रीलंकीय रक्षा सचिवेन च सप्तमे वार्षिक रक्षा संवादे रक्षा सहयोग द्विपक्षीय सम्बन्धाश्च समीक्षिताः। युवा कार्यक्रम खेल मन्त्रिणा अनुराग ठाकुरेण त्रिदिवसीय अखिल भारतीय ताइक्वांडो प्रतिस्पर्धा समुद्घाटिता। हरियाणा प्रदेशस्य मुख्यमन्त्रिणा मनोहर लाल खट्टरः प्रवर्तमान वर्षाय आय व्यय पत्रकं प्रस्तुतम्। स्वाध्यायशीलाः शुभचिन्तकाः, कार्यक्रमस्य अग्रिमः ज्ञानविज्ञानाख्यः प्रभागः सदैव अस्मान् गुरुज्ञानैः तृप्तं करोति। अत्र संस्कृतजगतः प्रसिद्धैः गुरुभिः सह साक्षात्कारः समाचर्यते। अद्यतने कार्यक्रमे अस्माभिः सह संवादार्थम् अतिथित्वेन समुपस्थितः अस्ति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये व्याकरण विभागाध्यक्षः कुलसचिवः प्रोफेसर राजधर मिश्रः। भवता समं संवादं साधयति सुरेश चन्द्र शर्मा।
प्रियाः संस्कृति सम्पोषकाः श्रोतृवर्याः, आकाशवाण्याम् अद्य अस्माकं मध्ये विराजन्ते जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य व्याकरण विभागाध्यक्षाः प्रोफेसर राजधर मिश्रवर्याः। एते इदानीं तत्र कुलसचिव पदमपि अलङ्कुर्वन्ति। अनेकविधशास्त्रस्य विद्वांसः इमे मूलतो वैयाकरणाः, अतः अद्य व्याकरण विषये एव चर्चां करिष्यामि। स्वागतम् अत्र भवतां श्रीमन्। स्वागतं भवताम् अन्येषां सर्वेषामपि श्रोतॄणां कृतेपि। मान्यवर, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् कस्याः अपि भाषायाः सम्यक् ज्ञानं केन माध्यमेन भवितुं शक्नोति, कथं तस्याः भाषायाः प्रयोगे लेखने च जनः दक्षो भवति, संस्कृतभाषायाः सम्यक् ज्ञानाय किम् आवश्यकं वर्तते, तत्र भवतां किम् अभिमतम् इति जिज्ञासा। इदानीं भवता यत् पृष्टं कस्याः अपि भाषायाः सम्यक् ज्ञानं केन माध्यमेन भवितुं शक्नोति, कथं तस्याः भाषायाः प्रयोगे लेखने च जनः दक्षो भविष्यति। अत्र प्रथमम् इदम् अवधेयं यत् भाषाणां विशेषतो मानवानां स्वकीयं मनसि चिन्तितं स्वाभिप्रायं प्रकटयितुं परस्परं व्यवहर्तुं वा अर्थात् भावाभिव्यक्तेः प्रमुखं साधनम् एव। भाषा एव मानवानां परस्परम् एको अन्यं प्रति व्यवहारसाधनं भवति। एषा हि भाषा शब्दमूला शब्दसमूहात्मिकैव, परं केवलं शब्दसमूह एव भावं प्रकटयितुं समर्थो न भवति। यावत्पर्यन्तं केनापि निश्चितक्रमेण नियतनियमरीत्या वा तस्य शब्दसमूहस्य प्रयोगो न भवति। अतः व्यवहारसाधनभूतायां भाषायां प्रयुक्तस्य शब्दस्य सम्यग् अर्थबोधाय नियमविशेषस्य ज्ञानम् आवश्यकं भवति। स नियम एव व्याकरणमिति कथ्यते। अतः कस्याः अपि भाषायाः सम्यक् ज्ञानं तदा एव सम्भवं यदा तस्याः भाषायाः व्याकरणस्य ज्ञानं भवेत्। अत एव संस्कृतभाषायाः अपि सम्यक् ज्ञानाय संस्कृतव्याकरणस्य ज्ञानम् अपि आवश्यकं भवति। मान्यवर्याः, सम्प्रति प्रश्नः यत् व्याकरणम् अन्येभ्यः शास्त्रेभ्यः प्रधानं कथ्यते, तत्र किं कारणम्, अत्र भवतां को विचारः? सत्यं, व्याकरणं सर्वशास्त्रेषु प्रधानं भवति। यतोहि व्याकरणं नाम शब्दानुशासनं शास्त्रमिति। व्याकरणशब्दस्य अर्थेन एव ज्ञायते, यतोहि व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः येन तद्व्याकरणम् अर्थात् व्याकृति साधनं व्याकरणम्। व्याकृतिश्च व्युत्पत्तिः, व्युत्पत्तिश्च विशेषेण उत्पत्तिः। तादृशविशेष निर्वचनं येन शब्दस्य अर्थस्य च स्पष्टज्ञानं सम्भवम्। एवं भूतं शब्दनिर्वचनकं विश्लेषणकं वा शास्त्रं भवति व्याकरणम्। एतेन शब्दस्य अनुशासनं नियमनं वा भवति, येन साधनेन तत् शब्दविश्लेषणसाधनं व्याकरणमिति। सर्वमपि शास्त्रं शब्दमयेव भवति, सर्वोऽपि व्यवहारः शब्देनैव प्रचलति। अतः सर्वस्यापि शब्दस्य विवेचकं शास्त्रं व्याकरणं, तथा सर्वेषामपि शास्त्राणां शब्दमयत्वात् न हि व्याकरणं विना कस्यापि शास्त्रस्य ज्ञानं सम्भवम्। तस्मात् सर्वेषु शास्त्रेषु व्याकरणस्य प्राधान्यं भवति। सर्वेषु शास्त्रेषु व्याकरणं प्रधानं कथ्यते। अतएव शब्दमयस्य वेदस्यापि प्रतिपादकम् अर्थबोधकं शास्त्रं व्याकरणमेव। अतः वेदस्य षडङ्गेषु मुख्यं मुखमिव प्रधानम् इदं व्याकरणं कथ्यते। वेदस्य साक्षात् उपकारकत्वात् इदम् अत्यन्तम् अन्तरङ्गम्, तस्मात् वेदाङ्गेषु
प्रधानं व्याकरणम् इत्यपि उच्यते। महोदयाः, बहुषु व्याकरणेषु सत्त्वपि पाणिनीय व्याकरणस्य अत्यन्तं महत्त्वं प्रतिपादयन्ति जनाः। तत्र किं कारणं संक्षेपेण सम्बोध्यताम्। सत्यं भवता उक्तम्। पाणिनीयं व्याकरणम् अत्यन्तं परीक्षितं सर्वांगपूर्णं वैदिकलौकिकोभय शब्द निर्वचनपूर्वक तत्तद् अर्थबोधनक्षमं वर्तते। इदं च अत्यन्तं सुनिबद्धं विलक्षणम्। अन्यत् व्याकरणं किमपि लौकिकशब्दनिर्वचनकमेव, किमपि वैदिकशब्दम् अधिकृत्य एव, परं पाणिनीयं व्याकरणं सर्वथोभयविधोपकारकं वर्तते। केषां शब्दानां निर्वचनम् अत्र इति प्रसंगे भाष्यकाराः कथयन्ति लौकिकं वैदिकं च। लौकिकं तावत् गौरस्वो पुरुषो हस्तिः, वैदिकं च इषेतूर्ज्वा इत्यादि। एवमेव शास्त्रीयलौकिकयोः सर्वव्यवहारं प्रथयति पाणिनिव्याकरणम्। यथा अयुण इत्यादि क्रमेण शास्त्रीयवर्णमालायाः क्रमः, चोकुः इत्यादि सूत्रेण लौकिकी वर्णमाला अपि अत्र प्रयुक्ता वर्तते। संख्याविषये च तद् यथा एकत्वादि संख्या, एवमेव बहुगणवतु दते इत्यादि संज्ञा। इत्थम् उत्सर्गापवाद न्यायेन अत्यन्तं सूक्ष्मेक्षिकयोपनिबद्धम् इदं व्याकरणम्। किञ्च सूत्रवार्तिकभाष्यादिदिशा सुव्यवस्थितं त्रिमुनिव्याकरणत्वेन प्रथितं पाणिनिव्याकरणम् अन्यव्याकरणेभ्यो अत्यन्तं विशिष्टं वर्तते। अतएव पाणिनीयव्याकरणस्य महत्त्वं, तस्य च अध्ययनम् अध्यापनम् अत्र सर्वत्र विद्वत्सु दृश्यते। सर्वेषु विद्यालयेषु महाविद्यालयेषु प्राच्योविद भयविद सर्वत्र शिक्षणसंस्थायां पाणिनिव्याकरणस्यैव प्रायः अध्ययनम् इदानीं प्रचलतीति। तस्मात् पाणिनीयव्याकरणम् अत्यन्तं महत्त्वपूर्णं विशिष्टं च वर्तते। अत्र नास्ति कश्चन सन्देहः। धन्यवादाः महोदयाः। अद्य व्याकरणविषये महत्त्वपूर्णं ज्ञानम् अस्माभिः सम्प्राप्तम्। वयं धन्याः एवं कामयामहे यदग्रेपि अन्यस्मिन् वार्ताप्रसङ्गे भवन्तः आगत्य अस्मान् उपकुर्वन्तु इति पुनरेकवारम् आभारं प्रकटयामि। धन्यवादः। भवतां समेषां कृतेपि संस्कृतभाषायाः प्रचाराय प्रसाराय भवन्तः सर्वेपि बद्धपरिकराः सन्ति। एतदर्थं सर्वेषां कृतेपि आभारम् अहमपि प्रकटयामि। एवमेव संस्कृतस्य विकासः भवेत् इति प्रार्थना। अस्तु, नमो नमः। श्रोतृवृन्दाः, कार्यक्रमस्य अग्रिमे श्रृंखलाक्रमे संस्कृतजगता समाचर्यमाणाः गतिविधयः प्रस्तोष्यन्ते। प्रस्तुतकर्ता अस्ति दिव्यानंद झाः। मध्यप्रदेशे उज्जयिनी स्थितेन महर्षि सान्दीपनि राष्ट्रिय वेद विद्या प्रतिष्ठानेन फरवरी मासस्य 25 दिनाङ्कतः 27 दिनाङ्कपर्यन्तम् अखिल भारतीय वेद सम्मेलनम् आयोज्यते। भारतीय दार्शनिकानुसन्धान परिषदः राजस्थान संस्कृत अकादम्याः जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य च संयुक्त संयोजने त्रिदिवसीया राष्ट्रिया संगोष्ठी एका आयोज्यते। एषा संगोष्ठी फरवरी मासस्य 27 दिनाङ्कतः मार्च मासस्य 1 दिनाङ्कपर्यन्तं प्रचलिष्यति। अस्य विषयः अस्ति जगद्गुरोः रामानन्दाचार्यस्य दार्शनिक जगत्। बिहारे दरभंगास्थेन कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयेन फरवरी मासस्य 21 दिनाङ्के अन्ताराष्ट्रिय मातृभाषा दिवसः आमानितः। श्रोतारः, अधुना बालवल्लरी भागे शिक्षाप्रदां कथां श्रोष्यन्ति भवन्तः। कथावाचिका अस्ति डॉक्टर साधना शर्मा। बालाः, किं भवन्तः जानन्ति यानस्य विषये? अद्य अहमेकां कवितां श्रावयामि यानस्य विषये। मार्गं पश्य यानं याति भोः,
मार्गं पश्य यानं याति भोः नानारूपं यानं नानावर्णं यानम् एकचक्रं यानं द्विचक्रकं यानं मार्गं पश्य यानं याति भोः त्रिचक्रकं यानं चतुश्चक्रं यानं मार्गं पश्य यानं याति भोः मार्गं पश्य। संस्कृताध्ययने लग्नाः धीमन्तः जनाः साम्प्रतम् एकं भारतं श्रेष्ठं भारतमित्याख्ये प्रभागे मुदिता वेतालः भाषात्रये पञ्चवाक्यानि शिक्षयिष्यति। प्रथमं वाक्यमस्ति उपनिषदः हिन्दूधर्मस्य महत्वपूर्णाः श्रुतिधर्मग्रन्थाः सन्ति। पहला वाक्य है उपनिषद हिंदू धर्म के महत्वपूर्ण श्रुति ग्रंथ हैं। कुमाऊनी में उपनिषद हिंदू धर्मक बहुते महत्वपूर्ण श्रुति धर्म ग्रंथ हैं। द्वितीयं वाक्यमस्ति उपनिषदां संख्या 800 प्राया अस्ति। दूसरा वाक्य है उपनिषदों की संख्या लगभग 108 है। कुमाऊनी में उपनिषद लगभग 108 हैं। तृतीयं वाक्यमस्ति मुख्याः उपनिषदः 13 सन्ति। तीसरा वाक्य है मुख्य उपनिषद 13 हैं। कुमाऊनी में मुख्य उपनिषद 13 हैं। चतुर्थं वाक्यमस्ति उपनिषदः संस्कृते उपनिबद्धाः सन्ति। चौथा वाक्य है उपनिषद संस्कृत में लिखे गए हैं। कुमाऊनी में उपनिषद संस्कृत में लिखी गई। पंचमं वाक्यमस्ति उपनिषदः वेदांत इति कथ्यन्ते। पांचवा वाक्य है उपनिषद वेदांत कहलाते हैं। कुमाऊनी में उपनिषदों हैं वेदांत कुनी। धन्यवादाः। श्रोतृवृन्दाः कार्यक्रमः अवसानतां प्रति याति। ततः पूर्वं परं आन्वीक्षिकी अंशं प्रस्तोष्यामः। अत्र गतसाप्ताहिक्यः इतिहासे घटिताः घटनाः प्रस्तोष्यन्ते। तावत् इह श्रूयन्ताम्। गतशताब्द्याः 96तमे वर्षे फरवरी मासस्य 21 दिनाङ्के प्रसिद्ध कवेः लेखकस्य च सूर्यकान्त त्रिपाठी निरालावर्यस्य जन्म अभवत्। गतशताब्द्याः 58तमे वर्षे फेब्रुवरी मासस्य 22 दिनाङ्के देशस्य प्रथमः शिक्षामन्त्री मौलाना अबुल कलाम आजाद इत्येतस्य पुण्यतिथिः परिपाल्यते। फरवरी मासे एव शबरी मातुः जन्मजयन्ती अपि परिपाल्यते। श्रोतृजनाः कार्यक्रमस्य अद्यतनः अङ्कः साम्प्रतम् अवसानं प्रति याति। कार्यक्रमस्य विषये स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु इति निवेदयामि। प्रतिक्रिया प्रेषणार्थम् अस्माकं ईमेल सङ्केतं सन्धारयन्तु यद्धि अस्ति संस्कृतसाप्ताहिकी@gmail.com। साम्प्रतं नवाङ्केन समम् अग्रिमे सप्ताहे आगन्तुं भवन्तः अस्मान् आज्ञापयन्तु। तावत् नमो नमः।